नमस्ते भगिनी। नमस्ते भगिनि। ॐ श्री गुरुभ्यो नमः। ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानञ्च। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं तत्सेवनौ व्यथितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथ ताञ्च वधूमसिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये मुमोच शापं ऋषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिस्सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नीं सङ्घैर्मुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य दुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारद तोत्थ लब्ध्वा तेषायशेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे भजद्भवन्तम् तस्मै मृणाल धवलेन सहस्रशीर्ष्णारूपेण बद्ध नुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत् प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभ मङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमनुज्ञातुं
तत्त्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रविधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Uttamam Bhagini. So a couple of places just for clarification. Fifth, second pata, fifth sloka, second pata. सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् Darshya Bhagini. Darsha. Darshya. Something. And then sixth, second pata. तोषाय शेषवपुषो ननु ते तपस्यन्. Yeah, flow la teshayan, it's verse 1. And the seventh one, first and second pada, are you combining or you are taking break, Bhagini? Breaking Bhagini. Very good. Just to dirgha a little bit. Shirshna, if you take when you flow, you could try to come, at least I heard it combining, but just take a little extra break, that's it. Okay. And okay, 10th first sloka, I think you are a little bit hesitant. Go ahead and do one more time. निस्सम्भ्रमस्त्वयमयाचितशापमोक्षः. Very good, Bhagini. 11th first pada. त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि. Very good. I think the flow, there was something you missed it last time. Now it's correct. Uttamam Bhagini. Namaste Bhagini. Namaste Bhagini. Yes, but you can start. Ata त्रयोविंशतितमं दशकं दक्षचरितम्. Sorry, 1 minute, Bhagini. 1 minute. I will see whether I can able to make her as a co-host, because if she is joining, I don't know her participant. Oh, yes, she is there. Yeah, now you go ahead. Sorry. From the beginning? Yes, Bhagini. In the beginning. अत त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानञ्च प्राचेतसस्तु भगवन् अपरो हि दक्षः त्वत्सेवनौ व्यथितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिताञ्च वधूमसिग्नी तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये स मुमोच शापम् भक्तोत्तमस्त्वृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौ गान् दौहित्रसूनुरत तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ
तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रञ्च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपति तां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्व भजत् भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुदुभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितञ्चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स रूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नुमयाभिषेपे निस्सम्भ्रमस्त्वयमयाचित शापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमा पवनालयेश नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते Uttamam Bhagini, Uttamam. Couple of places, just wanted to make sure I heard it properly. Third sloka, third pada. त्वत्स्तोत्रवर्णितमजापयदिन्द्रमाजौ. Very good. And fourth pada, fourth sloka, third and fourth you are trying to combine, right Bhagini? Yes, Bhagini. Okay, very good. As long as you combine, that is okay. I said that. Sixth, first line. Sixth pada, first line. स्तोत्रञ्च मन्त्रमपि नारदतोऽथ लब्ध्वा. Narada tadotha. You are saying one more tha, Bhagini. नारदतोऽथ. Naradatotha. Naradatotha. Something I'm hearing. नारदतोऽथ. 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 Yes. You are, don't say one more extra word. Naradatotha. I'm hearing it that way. Naradatotha. Just one to, one tha. On the flow, you are saying one extra tha too. Maybe. Stotrancha mantramapi naradatottha. Naradatottha. Correct, Penny. Naradatottha. Naradatottha. I'm taking it to that side. Naradatottha. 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 Correct. You are saying Naradatottha something. Narada, you are saying one more extra tha, I'm hearing it. As long as Naradatottha, that is correct. Stotrancha mantramapi naradatottha labdva. Like okay. That I'll say. Okay. Yes. 9, second pada. Second line, sorry. 9th, second? Second line. Second.
Nishankamankakrita No, sorry, second, not the third one, Bhagini, sorry, second. Nunam sarupya Nuna. girimapya. In the plural, Nunan, I hear that. In Nunam, as long as Makara you used, that's correct, Bhagini. Uttam. That's what I heard. Namaste, Bhagini. Yes. Namaste, Bhagini. Go ahead, Bhagini. अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्न परोऽपि दक्षः त्वत्सेवनौ व्यथितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरन्ददिथताञ्च वधूमसिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्त्ववृषिरनुग्रहमेव मेने षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैर्मुह्यदव शस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोत्थलब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नितिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात्थ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरौप्यगिरिमाप्यमहत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वं मया चितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा
तादृशस्त्वमवमां पवनालयेश। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। Uttam Bhagini. Only one place I just wanted to make sure I heard it properly. 10th sloka, first line. 10th श्लोक। First line. निस्सम्भ्रमस्त्वयं मया चित्तशापमोक्षः। Very good. 5 Maya. Okay. Dhanyavadak Bhagini. धन्यवादः। Namaste Bhagini. नमस्ते भगिनी। अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च प्राचेतसस्तु भगवन्न परो हि दक्षः त्वत्सेवनव्यधित सर्गविवृद्धिकामः आविर्बभूवित तदा लसदष्टबाहुः तस्मै वरं ददितताञ्च वधूमसिग्ने तस्यात्मसाज त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्तृषिरनुग्रहमेव मेने षष्ट्या तदो दुहितृभिसृजत कुलौघान् दौहित्रसूनुरत तस्य स विश्वरूपः त्वस्तोत्रवर्मितमजापयतीन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमत तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपतर्ष्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदोक्त लब्ध्वा दोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सखि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजत् भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुदिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात्त त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निस्सङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःशम्प्रमस्त्वयमयाचितशापमोक्षग वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधि भक्त्यात्मतत्त्वगतनैः समरे विचित्रं शत्रोरपि प्रममपास्य गतः पदन्ते त्वत्सेवनेन तिदिरेन्द्रवधोत्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे
दुष्टाशयेऽपि शुभतैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते Uttamam Bhagini. Only one place, I just want to hear it one more time. Second sloka, first pada. तस्यात्मसात्वयुतमी Ja. Sa, I hearing the sa, ja Bhagini. तस्यात्मजास् Yeah. At least I'm hearing the sa, tasyatma jas. जास् Yeah, that was only one. I didn't hear it properly. Thank you. Uttamam Bhagini. Namaste Bhagini. Bhagini. Namaste Bhagini. Okay. You can start Bhagini. Yeah. अथ त्रयोविंशतितमं दशकं दक्षसरितं चित्रकेतुभाख्यानं च प्रचास्येतसस्तु भगवन्नपरो हि दक्षः Sorry, Bhagini. Sorry. Start from the beginning. अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुभाख्यानं च प्राचेदसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यतितसर्ग विवृत्तिकामः आविर्बभूवित तथा लसतष्टबाहुः तस्मै वरं तदिततां च वतूमसिग्नि तस्यात्मजात्वयुतमी च पुनः सहस्रं श्रीनारतस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये समुमोच चापं भक्तोत्तमत्वऋषिरनुग्रहमेव मेने षष्ट्या ततो दुगिदुर्भिसृजद्धकुलौघान् तौ यित्रसूनुरत तस्य स विश्वरूपः त्वत्सूत्रवर्णितमचाभयन्त्रमाचौ देवद्दुदीयमहिमा खलु सर्वचैत्रः प्राक्चोरसेन विषये किल चित्रकेतुः पुद्रागृहीणिरुपदिरङ्गिरसप्रभावात् लप्त्वैकपुत्रमद तत्र हदे सबत्नी सङ्कैहमुद्यतवश्चस्तव माययासौ तन्नारतस्तु सममङ्गिरसा दयालुः सम्प्राप्य धावतु बदक्ष्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य किरा विमोहम् त्यक्त्वा त्वदर्शनवितौ निरुपतिन् नयुङ् स्तोत्रञ्च मन्त्रमपि नारतोत लब्ध्वा तोषाय शेषवबुषो ननु ते तपस्यन् विद्याधराधिपदितां सहि सप्तरात्रे लप्त्वाप्यकुण्डमदिरन्व भजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुदिसिद्धघनावृतेन प्रातुर्भवन्न चिरतो नुदिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलिरतचोऽपि लक्षलक्षं वर्षाणि वर्षुलमणा भुवनेषु कामम् सङ्घाभयन् गुणगणं तव सुन्दरीभिः सङ्गादिरेकरहितो ललितं चचार अद्यन्तशङ्कविलाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाभ्य मगः समाजे निःशङ्कमङ्गकृतवल्लभ मङ्गजारिं तं शङ्करं परिहसन्नु मयाभिचेपे निःसम्भ्रमस्त्वयमयाचित चापमोक्षः वृद्धासुरध्वमुपकम्य सुरेन्द्रयोधी
भक्त्यात्मतत्त्वगदनै समरे विचित्रम् शत्रुरपि ब्रह्ममपास्य गदपदन्ते त्वत्सेवनेन दिदिरिन्दिरवदोत्यतापि तान् प्रत्युदेन्द्र सुहृतो मरुधोऽपि लेपे दुष्टाशयोऽपि सुपतैव भवन्निषेवा तद्दादृशस्तवमवमां पवनालयेश नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते. Uttam Bhagini, Uttam Bhagini. Couple of places. I just want to make sure I heard it properly. Yeah. Second pada, this is second sloka. Third pada, you say that Bhagini? Yeah. Naikatravasham rishaye chamumocha chapam. Sorry. One more time, Bhagini, sorry. Naikatravasam rishaye samumocha chapam. No. Vasham rishaye. No, Bhagini. Naikatravasam rishaye. Mru, that is mrishaye. Im and ru, don't say separately. Naikatravasam mru. Okay, you are combining and telling. Not a combining, that is a one word. Im is not separate, ru is not separate. Oh, okay. Which you following Tamil script? Tamil script. No. Im and ru, that is a one word mru. Mrushya, okay. Vasa mrushaye sam, okay. Vasam rishaye, no. Okay. Naikatra vasam rishaye, okay. Okay. And the third sloka, third pada. One more times you say? Tatstotra varnita machaba yedindra majau. Bayadindra, Bhagini. Bayadindra. I'm hearing it Indra. Okay. I am telling Majaba Yedindra. Okay. Yedindra. Okay. Majaba Yedindra. Okay. Majaba Yedindra Majau. Okay. Majabayam Tindra. Okay, so sorry, Bhagini. Something I'm hearing it. Okay. Eighth sloka, second pada. Okay. Varshani Arshulamana Bhuvaneshu Kamam. Okay. And ninth sloka, fourth pada. Tam Shankaram Pariyasanmaya Vichepe. Okay. I don't know what I heard it. Sorry, Bhagini. 11th sloka, third and fourth. Two. Dushta chayepi supataiva. Sha. Not cha. Sha. Cha. Dushtasha. Okay. Dushtasha. Okay. Sha, I am saying. Yes, no, cha. At least I am hearing it as a cha, Bhagini. Dushtasha yepi shubhadaiva bhavan nisheva. Sorry, nisheva. Dushta chayebi supataiva bhavan nisheva. You listen yourself. This one, you record and listen. You are saying as a cha. Dushta cha. Something, I mean, sha. Okay. I'm not hearing it properly. Shankara sha. Okay. That's okay. You corrected yourself. The fourth line. Tadda drushatava mavamam. Pavanala yesh. Not a tava. Twamava. Okay. Tadda drushatva mam Pavanala yesh. Okay. Thank you. Dhanyavad. Thank you. Dhanyavad.